श्री शनि रक्षा कवचम् शनैश्चरं नमस्यामि। नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रह सत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि। पालय स्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यश। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो। कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनि रक्षा कवचम् शनैश्चरं नमस्यामि। नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रह सत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि। पालय स्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यश। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो। कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनि रक्षा कवचम् शनैश्चरं नमस्यामि। नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रह सत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि। पालय स्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यश। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो। कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनि रक्षा कवचम् शनैश्चरं नमस्यामि। नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रह सत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि। पालय स्व मम। प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यशः। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनिरक्षा कवचम्। शनैश्चरं नमस्यामि नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रहसत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि पालयस्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यशः। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनिरक्षा कवचम्। शनैश्चरं नमस्यामि नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रहसत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि पालयस्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनित्यशः। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु। श्री शनिरक्षा कवचम्। शनैश्चरं नमस्यामि नीलवर्णं दयानिधिं सूर्यपुत्रं महाभागं रक्ष मां ग्रहसत्तमा। नीलाम्बरधरं देवं नीलमाल्योपशोभितं छायापुत्रं नमस्यामि पालयस्व मम प्रभो। क्रूरदृष्टिं शुभकरं कर्मफलप्रदायकं नमामि त्वां महाभागं रक्ष मां भयतः सदा। अधोमुखं स्थितं देवं न्यायमार्गप्रवर्तकं भक्तानुग्रहकर्तारं नमामि शनैश्चरम्। यस्य दृष्ट्या महादेवोऽपि स्मरति स्वकर्मणां तं नमामि ग्रहश्रेष्ठं रक्ष मां शरणागतं। न भयं तस्य जायेत त्वत्प्रसादान् महाग्रह यः स्मरेते पदाम्भोजं रक्ष मां शनिनेत्यश। दारुणानि च दुःखानि क्लेशान्नाशय मे प्रभो कृपां कुरु मयि नित्यं नमस्ते सूर्यनन्दन। सर्वबाधा प्रशमनं सर्वसौख्यप्रदायकं त्वदीयं कवचं दिव्यं पालयस्व मम प्रभो। नीलवर्णं विशालाक्षं भयानां भयकारकं भक्तानां भयहारं त्वां नमामि शनैश्चरम्। यः पठे श्रद्धया नित्यं कवचं शनिसङ्गितं तस्य पीडा न भवति प्रसन्नो भव शनि प्रभु।